सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः। वन्देऽहं मङ्गलात्मानं भासदुवं वेदविग्रहं याज्ञवैक्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः। जितेन्द्रियं जितक्रोधः सदा ध्यानपरायणं आनन्दं निलयं वन्दे योगानन्दमुनीश्वरं। वेदान्तवेद्यं सकलादवैद्यं दया सुधा सिन्धुरनन्तरूपं श्रेयाज्ञवैज्ञं परिपूर्णचन्द्रं श्रीमद्गुरो नित्यमहं नमामि। गणनाथः सरस्वती रविशुक्रो बृहस्पति पञ्चैतानि स्मरं नित्यो वेदवाणि प्रवर्तते। वन्दे श्री शारदां देवी विष्णाधि पञ्चदेवताः गुरुं च रामचन्द्रं च वासुदेवाभिधानकं। वेदः शिव शिवो वेदो वेदध्यायि सदाशिव तस्मान्नित्यप्रयुक्तेन वेद एव सदा पठेत्। हरेः ॐ। गणानां त्वा गणपतिं हवामहे, प्रियाणां त्वा प्रियपतिं हवामहे, निधीनां त्वा निधिपतिं हवामहे। वसो मम श्रीमन्महासरस्वत्यै।